सुन्दरकाण्ड षष्ठः सर्गः रावणगृहावेक्षणम् सनिकामं विमानेषु विषण्णः कामरूपधृत् विचचारा पुनर्लङ्कां लाघवेन समन्वितः आससादाथ लक्ष्मीवान् राक्षसेन्द्रनिवेशनं प्राकारेणार्कवर्णेन भास्वरेणाभिसंवृतं रक्षितं राक्षसैर्भीमैः सिंहैरिव महद्वनं समीक्षमाणो भवनं चकाशे कपिकुञ्जरः रूप्यकोपहितैश्चित्रैस्तोरणैर्हेमभूषितैः विचित्राभिश्च कक्ष्याभिर्द्वारैश्चारुचिरैर्वृतं गजास्तैर्महामात्रैः शूरैश्च विगतश्रमैः उपस्थितमसंहारैः संहायैर्हयैस्यन्दनयायिभिः सिंहव्याघ्रातनोत्राणैर्दान्ता काञ्चनराजतैः घोषवद्भिर्विचित्रैश्च सदा विचरितं रथैः बहुरत्नसमाकीर्णं परार्ध्यासनभाजनं महारथसमावासं महारथमहासनं दृश्यैश्च परमोदारैस्तैश्च मृगपक्षिभिः विविधैः बहुसाहस्रैः परिपूर्णं समन्ततः विनीतैरन्तपालैश्च रक्षोभिश्च सुरक्षितं मुख्याभिश्च वरस्त्रीभिः परिपूर्णं समन्ततः मुदितप्रमदारत्नं राक्षसेन्द्रनिवेशनं वराभरणसंह्रादैः स्वनं तद्राजगुणसम्पन्नं मुखैश्च वरचन्दनैः महाजनैः समाकीर्णं सिंहैरिव महध्वनं भेरीमृदङ्गाभिरुतं शङ्खघोषविनादितं नित्यार्चितं पर्वहुतं पूजितं राक्षसैः सदा समुद्रमिव गम्भीरं समुद्रमिव निस्वनं महात्मानो महाद्वेष्मा महारत्नपरिच्छदं महारत्नसमाकीर्णं ददर्श स महाकपिः विराजमानं वपुषा गजाश्वरथसङ्कुलं लङ्काभरणमित्येवासो मन्यत महाकपिः चचार हनुमांस्तत्र रावणस्य समीपतः गृहाद् गृहं राक्षसानामुद्यानानि च वानरः वीक्षमाणो ह्यसन्त्रस्तः प्रासादांश चचारसः अवप्लुत्य महावेगः प्रहस्तस्य निवेशनं ततोऽन्यत्पुप्लुवे वेश्मा महापार्श्वस्य वीर्यवान् अथ मेघप्रतीकाशं कुम्भकर्णनिवेशनं विभीषणस्य च तथा पुप्लुवे स महाकपिः महोदरस्य च गृहं विरूपाक्षस्य चैव हि विद्युज्जिह्वस्य भवनं व्युद्युन्मालेस्तथैव च वज्रदंशस्य च तथा पुप्लुवे स महाकपिः शुकस्य च महावेगः सारणस्य च धीमतः तथा चेन्द्रजितो वेश्मा जगामाहर्योथपः जम्बुमाले समालेश्च जगामा भवनं ततः रश्मिकेतोश्च भवनं सूर्यशत्रोस्तथैव च वज्रकायस्य च तथा पुप्लुवे स महाकपिः धूम्राक्षस्य च सम्पातेर्भवनं मारुतात्मजः विद्युद्रूपस्य भीमस्य घनस्य विघनस्य च शुकनासस्य वक्रस्य शठस्य विकटस्य च ह्रस्वकर्णस्य दंष्ट्रस्य रोमशस्य च रक्षसा युद्धोन्मत्तस्य मत्तस्य द्विजग्रीवस्य रक्षसः विद्युज्जिह्वानां तथा हस्तिमुखस्य च करालस्य पिशाचस्य शोणिताक्षस्य चैव हि क्रममाणः क्रमेणैव हनुमान्मारुतात्मजः
तेषु तेषु महार्हेषु भवनेषु महायशाः तेषां वृद्धिं ददर्श स महाकपिः सर्वेषां समतिक्रम्य भवनानि समन्ततः आससादाथ लक्ष्मीवान् राक्षसेन्द्रनिवेशनं रावणस्योपशायिन्यो ददर्श हरिसत्तमः विचरन् हरिशार्दूलो राक्षसी विकृतेक्षणाः शूलमुद्गरहस्ताश्च शक्तितोमरधारिणीः ददर्शा विविधान् गुल्मांस्तस्या रक्षपतेर्गृहे राक्षसांशा महाकायान्नानाः प्रहरणोद्यतान् रक्तान् श्वेतान् सितांशापि हरितांशा महाजवान् कुलीनान् रूपसम्पन्नान् गजान् परगजारुजान् निष्ठितान् गजशिक्षायामैरावतसमान् युधि निहन्त्रोन् परसैन्यानां गृहे तस्मिन् ददर्श सः क्षरतश्च यथा मेघान् स्रवतश्च यथा गिरीन् मेघस्तनितनिर्घोषान् दुर्धर्षान् समरे परैः सहस्रं वाहिनीस्तत्र जाम्बूनदपरिष्कृताः ददर्श राक्षसेन्द्रस्य रावणस्य निवेशने शिबिका विविधाकाराः स कपिर्मारुतात्मजः हेमजालपरिच्छन्नास्तरुणादित्यवर्चसः लतागृहाणि विचित्राणि चित्रशालागृहाणि च क्रीडागृहाणि चान्यानि दारुपर्वतकानपि कामस्याग्रहकं रम्यं दिवाग्रहकमेव च ददर्श राक्षसेन्द्रस्य रावणस्य निवेशने समन्दरगिरिप्रख्यं मयूरस्थानसङ्कुलं ध्वजा यष्टिभिराकीर्णं ददर्श भवनोत्तमम् अनेकरत्नसङ्कीर्णं निधिजालसमावृतं धीरनिष्ठितकर्मान्तं गृहं भूतपतेरिव अर्चिभिश्चापि रत्नानां तेजसा रावणस्य च विरराजाथ दद्वेष्मा रश्मिभिः जाम्बूनदमयान्येव शयानान्यासनानि च भाजनानि च शुभ्राणि ददर्श हरियूथपः मध्वासावकृतः क्लेदं मणिभाजनसङ्कुलं मनोरममसंबाधं कुबेरभवनं यथा नूपुराणाञ्च घोषेण काञ्चीनां निनदेन च मृदङ्गतलघोषैश्चाघोषवद्भिर्विनादितं प्रासादसङ्घातयुतं श्रीरत्नशतसङ्कुलं सुव्यूढकक्ष्यं हनुमान् प्रविवेश महागृहम्। ॐ तत्सदिति श्रीमद्रामायणे वाल्मीकि आदिकाव्ये चतुर्विंशतिसहस्रिकायां संहितायां सुन्दरकाण्डे रावणगृहावेक्षणं नाम षष्ठः सर्गः। अथ सप्तमः सर्गः पुष्पकदर्शनम्। सवेश्मजालं बलवान् ददर्श व्यासक्तवैडूर्यसुवर्णजालं यथा महत्प्रावृषिमेघजालं व्युद्यत्पिनद्धं सविहङ्गजालम् निवेशनानां विविधाश्च शालाः प्रधानशङ्कायुधचापशालाः मनोहराश्चापि पुनर्विशाला ददर्श वेश्मादृशु चन्द्रमचालाः गृहाणि नानावसुराणि तानि देवासुरैश्चापि सुपूजितानि सर्वैश्च दोषैः परिवर्जितानि कपि ददर्श स्वबलार्जितानि तानि प्रयत्नाभिसमाहितानि मयेन साक्षादिव निर्मितानि महीतले सर्वगुणोत्तराणि ददर्श लङ्काधिपतेर्गृहाणि ततो ददर्शोर्चितमेघरूपं मनोहरं काञ्चनचारुरूपं रक्षोधिपस्यात्मबलानुरूपं गृहोत्तमं ह्यप्रतिरूपरूपं महीतले स्वर्गमिव प्रकीर्णं श्रिया ज्वलन्तं बहुरत्नकीर्णं नानातरूणां कुसुमावकीर्णं गिरेरिवाग्रं रजसावकीर्णं
नारी प्रवेकैरिव दीप्यमानं तटिद्भिरम्भोदवदर्च्यमानं हंसप्रवेकैरिव बाह्यमानं श्रियायुतं खे सुकृतां विमानं यथा नगाग्रं बहुधातुचित्रं यथा नभश्चाग्रहचन्द्रचित्रं ददर्श युक्तीकृतमेघचित्रं विमानरत्नं बहुरत्नचित्रम् महीकृता पर्वतराजिपूर्णा शैलाः कृता वक्षवीतानरूपूर्णाः वृक्षाकृताः पुष्पवितानपूर्णाः पुष्पं कृतं केसरपत्रपूर्णं कृतानि वेश्मानि च पाण्डुराणि तथा सुपुण्यान् पुष्पाण्यपि पुष्कराणि पुनश्च पद्मानि सकेसराणि धन्यानि चित्राणि तथा वनानि पुष्पाह्वयं नाम विराजमानं रत्नाप्रभाभिश्च विघूर्णमानं वेश्मोत्तमानामपि चोच्यमानं महाकपिस्तत्र महाविमानं कृताश्च वैडूर्यमया विहङ्गारूप्यप्रवालैश्च यथा विहङ्गाः चित्राश्च नानावसुभिर्भुजङ्गा जात्यानुरूपास्तुरगाः शुभाङ्गाः प्रवालजाम्बूनदपुष्पपक्षाः सलीलमावर्जितजिह्मपक्षाः कामस्य साक्षादिव भान्तिपक्षाः कृता विहङ्गाः सुमुखा सुपक्षाः नियुज्यमानास्तु गजा सुहस्ताः सकेसराच्चोत्पलपत्रहस्ताः बभूव देवी च कृता सुहस्ता लक्ष्मीस्तथा पद्मिनी पद्महस्ता इतीव तद्गृहमभिगम्य शोभनं सविस्मयो नगमिव चारुशोभनं पुनश्च तत्परमसं सुगन्धिसुन्दरं हिमात्यये नगमिव चारुकन्दरं ततः स तां कपिराभिपत्यपूजितं चरन् पुरीं दशमुखबाहुपालिताम् अदृश्यतां जनकसुतां सुपूजितं सुदुःखितः पतिगुणवेगनिर्जिताम् ततस्तदा बहुविधभावितात्मनः कृतात्मनो जनकसुतां सुवर्त्मनः आपश्यतो भवदतिदुःखतं मनः सुचक्षुषः प्रविचरतो महात्मनः। ॐ तत्सदिति श्रीमद्रामायणे वाल्मीकि आदिकाव्ये चतुर्विंशतिसहस्रिकायां संहितायां सुन्दरकाण्डे पुष्पकदर्शनं नाम सप्तमः सर्गः। अथ अष्टमः सर्गः पुष्पकानुवर्णनम्। स तस्य मध्ये भवनस्य संस्थितं महद्विमानं बहुरत्नचित्रितं प्रतप्तजाम्बोनदजालकृत्रिमं ददर्श वीरः पवनात्मजः कपिः तदप्रमेया प्रतिकारकृत्रिमं कृतं स्वयं साध्विति विश्वकर्मणा दिवं गतं वायुपथे प्रतिष्ठितं यजाजतादित्यपथस्य लक्ष्मवत् न तत्र किञ्चन्न कृतं प्रयत्नतो न तत्र किञ्चन्न महार्हरत्नवत् न ते विशेषानि यथा सुरेष्वपि न तत्र किञ्चन्न महाविशेषवत् तपः समाधानपराक्रमार्जितं मनः समाधानविचारचारिणम् अनेकसंस्थानविशेषनिर्मितं ततस्ततुल्य विशेषदर्शनं मनः समाधाय तु शीघ्रगामिनं दुरावरं मारुततुल्यगामिनं महात्मनां पुण्यकृतां महर्दिनां यशस्विनामग्र्यमुदामिवालयं विशेषमालम्ब्य विशेषसंस्थितं विचित्रकूटं बहुकूटमण्डितं मनोभिरामं शरदिन्दुनिर्मलं विचित्रकूटं शिखरं गिरेर्यथा वहन्ति यं कुण्डलशोभितानन महाशनाम व्योमचरा निशाचराः निवृत्तविध्वस्तविशाललोचना महाजवा भूतगणा सहस्रशः
वसन्तपुष्पोत्करचारुदर्शनं वसन्तमासादपि कान्तदर्शनं विमानमुत्तमं ददर्श तद्वानरवीरसत्तमः। ॐ तत्सदिति श्रीमद् रामायणे वाल्मीकि आदिकाव्ये चतुर्विंशतिसहस्रिकायां संहितायां सुन्दरकाण्डे पुष्पकानुवर्णनं नाम 8मः सर्गः।